శ్రీమన్నారాయణీయము దశకం 7 హిరణ్యగర్భోత్పత్తి. ఏవం దేవ చతుర్దశాత్మకజగద్రూపేణ జాతః పునః తస్యోర్ధ్వం ఖలు సత్యలోకనిలయే జాతోసి ధాతా స్వయం యం శంసంతి హిరణ్యగర్భమఖిల त्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकारविकसन् नानासिसृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत्त्वं जगतां पतेतपतपेत् एवं हि वैहायसी वाणी मे नमशिश्रवश्रुतिसुखां कुर्वंस्तपः प्रेरणाम्। कोऽसौ मामवदत्पुमानिति चला पूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतं माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखाः भावास्तु दूरङ्गताः सान्द्रानन्दझरी च यत्र परम ज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमणि श्यामावदातत्विषो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथाविधोन्नतपदाः दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्तसर्वशमलं वैकुण्ठरूपं जयेत्। नानादिव्यवधूजनैरभिवृता विद्युल्लतातुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीयदिव्यविभवं तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकात् या कल्पदी प्राकृती श्रीवत्साङ्कितमात्तकौस्तुभमणि छायारुणङ्कारणं विश्वेषां तव रूपमैक्षतविधिः तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचां चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसिता स्यन्दप्रसन्नाननं राजत्कम्बुगदारिपङ्कजधरा श्रीमद्भुजामण्डलं स्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृतसम्भ्रमः कमलभूः त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैतभवत्स्वरूपपरमेत् या चेष्टतं त्वां भजे आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिः बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरां तच्चित्तगूढस्वयं
सृष्टौ तं समुदैरयः स भगवन् उल्लासयुल्लाघतां కృష్ణ. హిరణ్యగర్భోత్పత్తి అను 7వ దశకం సమాప్తము. ద్వితీయ స్కంధ పరిచ్ఛేదము సమాప్తము. ఓం నమో వాసుదేవాయ.